हरि ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतिदस्येदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनेवती धीनामवित्रयवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म भवेश्वस्तवैन्द्वयं दाना स्तनवं विषेमा मह्यन्नमन्दां प्रतिशस्त्रस्त्रस्त्वयाध्यक्षेण मृदनाजयेम मम देवाविहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यं वादभवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्या होता रावनिषन्तपूर्वे दृष्टास्याम मनुवासुवीराः मह्यं यजन्तु मम यानि हव्याकोतिः सत्या मनसो मे अस्तु येनो मानिकाङ्गतमक्षराहं विश्वे देवासो अधिवोचतामि देवी ईश्वरिर्वेररणः कृणोत विश्वे देवास यह वीरयध्वं माहास्महि प्रजया मातनोभिर्मारथ मद्विषते सोमराजन् अग्निर्मण्यं वरदनदं वरस्तादुदभ्यो गोपा परिबाहिनस्त्वं प्रत्यञ्जो यन्तु निगतपुनस्ते महिषां चक्रं प्रबुधा विनेशतु धाता धागृणां भुवनस्य स्फुटद्देवगो सवितारमभिमादिशाहो यमं यज्ञमिश्रुनो भाबृहस्पतिर्देवाः पान्तु यजमानन्यद्धातु उरुव्यजानो महिषः शर्म यगुंसतस्मिन् हवे पुरुहोतः पुरुक्षो सनप्रजाये हर्येश्वमडयेन्द्रमानो रैरिषो मापरादाः येन सपत्ना अपते भुवन्विन्द्राग्निभ्यामववादामहेतान् वसवो रुद्रा आदित्या उपरिस्पृशं मोक्रं चेत्तार मधिराजमक्रन् अर्वाञ्चमिन्द्रममुदो हवामहे योगो जिद्धनजिदोष्वजिद्यः यमन्नो यज्ञं विहवेजुषस्वास्य गुर्मो हरिवो मेदिनन्द्वा देवीं वाचमजनेन्द्रदेवास्ता विश्वरूपा पशवो वदन्ति सा नो मन्द्रेशमोर्जन्दुहानाभिर्वागस्मानुपसुष्टुदयितु अयं मुहूर्त शुभमुहूर्तो अस्तु एतत्समुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु अक्षतలు అందరూ కుడికాలు ముందు పెట్టి